ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम त्रयोदशोऽध्यायः. In some of the Bhagavad Gita, this shloka is not there, but since it is there, we will see. अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतत् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। सप्तमे अध्याये सूचिते द्वे प्रकृति ईश्वरस्य त्रिगुणात्मिका अष्टधा भिन्ना अपरा संसारहेतुत्वात् परा च अन्या जीवभूता क्षेत्रज्ञलक्षणा ईश्वरात्मिका याभ्यां प्रकृतिभ्यामीश्वरः जगदुत्पत्तिस्थितिलयहेतुत्वं प्रतिपद्यते। तत्र क्षेत्र क्षेत्रज्ञ लक्षण प्रकृतिद्वय निरूपणद्वारेण तद्वतः ईश्वरस्य तत्त्वनिर्धारणार्थं क्षेत्राध्यायः आरभ्यते। अतीतानन्तराध्याये च अद्वेष्टा सर्वभूतानां इत्यादिना यावत् अध्याय परिसमाप्तिः तावत् तत्त्वज्ञानीनां सन्न्यासिनां निष्ठा यथा ते वर्तन्ते इत्येतत् उक्तम्। केन पुनः ते तत्त्वज्ञानेन युक्ताः यथोक्तधर्माचरणात् भगवतः प्रियाः भवन्ति इति। एवम् अर्थश्च अयम् अध्यायः आरभ्यते। प्रकृतिश्च त्रिगुणात्मिका सर्वकार्यकरणविषयाकारेण परिणता पुरुषस्य भोगापवर्गार्थकर्तव्यतया देहेन्द्रियाद्याकारणे कारे देहेन्द्रियाद्याकारेण संहन्यते। सः अयं संघातः इदं शरीरं तत् एतद् भगवान् उच्यते। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञः इति तद्विदः। इदम् इति सर्वनाम्ना उक्तं विशिनष्टि शरीरम् इति। हे कौन्तेय, क्षतत्राणात् क्षयात् क्षरणात् क्षेत्रवद्वा अस्मिन् कर्मफलनिष्पत्तेः क्षेत्रम् इति शब्दः एवं शब्दपदार्थकः क्षेत्रम् इत्येवम् अभिधीयते कथ्यते। एतत् शरीरं क्षेत्रं यः वेत्ति विजानाति। आपादतलमस्तकं ज्ञानेन विषयीकरोति स्वाभाविकेन औपदेशिकेन वा वेदनेन विषयीकरोति विभागशः तं वेदितारं प्राहुः कथयन्ति क्षेत्रज्ञः इति। इति शब्दः एवं शब्दपदार्थकः एव पूर्ववत् क्षेत्रज्ञः इत्येवम् आहुः। के तद्विदः तौ
क्षेत्रक्षेत्रज्ञौ ये विदन्ति ते तद्विदः। एवं क्षेत्रक्षेत्रज्ञौ उक्तौ किम् एतावन्मात्रेण ज्ञानेन ज्ञातव्यौ इति न इति उच्यते। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। क्षेत्रज्ञं यथोक्तलक्षणं चापि मां परमेश्वरम् असंसारिणं विद्धि जानीहि। सर्वक्षेत्रेषु यः क्षेत्रज्ञः ब्रह्मादिस्तम्भपर्यन्तानेकक्षेत्रोपाधिप्रविभक्तः तं निरस्तसर्वोपाधिभेदं सदसदादिशब्दप्रत्ययागोचरं विद्धि इति अभिप्रायः। हे भारत, यस्मात् क्षेत्रक्षेत्रज्ञेश्वराश्वरयाथात्म्य व्यतिरेकेण न ज्ञानगोचरम् अन्यत् अवशिष्टम् अस्ति। तस्मात् क्षेत्रक्षेत्रज्ञयोः ज्ञेयभूतयोः यज्ञानं क्षेत्रक्षेत्रज्ञौ येन ज्ञानेन विषयीक्रियेते तत् ज्ञानं सम्यक् ज्ञानम् इति मतम् अभिप्रायः मम ईश्वरस्य विष्णोः। ननु सर्वक्षेत्रेषु एकः एव ईश्वरः, न अन्यः तद्व्यतिरिक्तः भोक्ता विद्यते चेत् ततः ईश्वरस्य संसारित्वं प्राप्तम्। ईश्वरव्यतिरेकेण वा संसारिणः अन्यस्य अभावात् संसाराभावप्रसङ्गः तच्च उभयम् अनिष्टम्। बन्धमोक्षतद्धेतुशास्त्रानर्थक्यप्रसङ्गात् प्रत्यक्षादिप्रमाणविरोधाच्च प्रत्यक्षेण तावत् सुखदुःखतद्धेतुलक्षणः संसारः उपलभ्यते। जगद्वैचित्र्योपलब्धेश्च धर्माधर्मनिमित्तः संसारः अनुमीयते। सर्वम् एतत् अनुपपन्नम् आत्मेश्वरैकत्वे न ज्ञानाज्ञानयोः अन्यत्वेनोपपत्तेः। दूरमेते विपरीते विषूचि अविद्याया च विद्येति ज्ञाता। तथा तयोः विद्याविद्याविषययोः फलभेदो अपि विरुद्धः निर्दिष्टः श्रेयश्च प्रेयश्च इति। विद्याविषयः श्रेयः, प्रेयस्तु अविद्याकार्यम् इति। तथा च व्यासः द्वौ इमौ अथ पन्थानौ इत्यादि। इमौ द्वावेव पन्थानौ इत्यादि च। इह च द्वे निष्ठे उक्ते अविद्या च सह कार्येण हातव्या इति श्रुतिस्मृतिन्यायेभ्यः अवगम्यते। श्रुतयः तावत् इह चेदवेदीदथ सत्यम् अस्ति, न चेत् इह अवेदीन् महती विनष्टिः। तमेवं विद्वान् अमृत इह भवति, नान्यः पन्था विद्यते अयनाय। विद्वान् न बिभेति कुतश्चन, अविदुषः तु अथ तस्य भयं भवति। अविद्यायाम् अन्तरे वर्तमानाः ब्रह्मवेद ब्रह्मैव भवति। अन्यः असौ अन्यः अहमस्मि इति न स वेद, यथा पशुरेव सह देवानाम्।
आत्मवित् यः सः इदं सर्वं भवति यदा चर्मवत् इत्याद्याः सहस्रशः स्मृतयश्च अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः समं पश्यन् हि सर्वत्र इत्याद्याः न्यायतश्च सर्पान् कुशाग्राणि तथो तथोदपानं ज्ञात्वा मनुष्याः परिवर्जयन्ति अज्ञानतः तत्र पतन्ति केचित् ज्ञाने फलं पश्य यथा विशिष्टम् तथा च देहादिषु आत्मबुद्धिः अविद्वान् रागद्वेषादिप्रयुक्तः धर्माधर्मानुष्ठानकृत् जायते म्रियते च इति अवगम्यते देहादि व्यतिरिक्तात्मदर्शिनः रागद्वेषादि प्रहाणापेक्ष धर्माधर्म प्रवृत्त्युपशमात् मुच्यन्ते इति न केनचित् प्रत्याख्यातुं शक्यं न्यायतः तत्र एवं सति क्षेत्रज्ञस्य ईश्वरस्य एव सतः अविद्याकृतोपाधिभेदतः संसारित्वम् इव भवति यथा आत्मनः देहादि आत्मत्वम् आत्मनः सर्वजन्तूनां हि प्रसिद्धः देहादिषु अनात्मत्सु आत्मभावः निश्चितः कृतः यथा स्थानौ पुरुषनिश्चयः न च एतावता पुरुषधर्मः स्थानोः भवति स्थाणुधर्मः वा पुरुषस्य तथा न चैतन्यधर्मः देहस्य देहधर्म वा चैतन्यस्य सुखदुःखमोहात्मकत्वादिः आत्मनः न युक्तः अविद्याकृतत्वाविशेषात् जरामृत्युवत् न अतुल्यत्वात् इति चेत् स्थाणुपुरुषौ ज्ञेयौ एव सन्तौ ज्ञात्रा अन्योन्यस्मिन् अध्यस्तौ अविद्यया देहात्मनः तु ज्ञेयज्ञात्रोः एव इतरेतराध्यासः इति न समदृष्टान्तः अतः देहधर्मः ज्ञेयः अपि ज्ञातुः आत्मनः भवति इति चेत् न अचैतन्यादिप्रसङ्गात् यदि हि ज्ञेयस्य देहादेहे क्षेत्रस्य धर्माः सुखदुःखमोहेच्छादयः ज्ञातुः भवन्ति तर्हि ज्ञेयस्य क्षेत्रस्य धर्माः केचित् आत्मनः भवन्ति अविद्याध्यारोपिताः जरामरणादयस्तु न भवन्ति इति विशेषहेतुः वक्तव्यः न भवन्ति इति अस्ति अनुमानम् अविद्याध्यारोपितत्वात् जरामरणादिवत् इति हेयत्वात् उपादेयत्वाच्च इत्यादि तत्र एवं सति कर्तृत्वभोक्तृत्वलक्षणः संसारः ज्ञेयस्थः ज्ञातरि अविद्यया अध्यारोपितः इति न तेन ज्ञातुः किंचित् दुष्यति यथा बालैः अध्यारोपितेन आकाशस्य तलमलिनत्वादिना एवं च सति सर्वक्षेत्रेषु अपि सतः भगवतः क्षेत्रज्ञस्य ईश्वरस्य संसारित्वगन्धमात्रमपि नाशङ्क्यम् न हि क्वचिदपि लोके अविद्याध्यस्तेन
धर्मेण कस्यचित् उपकारः अपकारः दृष्टः यत्तु उक्तं न समः दृष्टान्तः इति तत् असत्। कथम् अविद्याध्यासमात्रं हि दृष्टान्तदार्ष्टान्तिकयोः साधर्म्यं विवक्षितम् तत् न व्यभिचरति यत्तु ज्ञातरी व्यभिचरति इति मन्यसे तस्यापि अनैकान्तिकत्वं दर्शितं जरादिभिः। अविद्यावत्वात् ज्ञेयस्य संसारित्वम् इति चेत् न अविद्यायाः तामसत्वात्। तामसः हि प्रत्ययः आवरणात्मकत्वात् अविद्या विपरीतग्राहकः संशयोपस्थापकः वा अग्रहणात्मकः वा विवेकप्रकाशभावे तद् अभावात्। तामसे च आवरणात्मके तिमिरादिदोषे सति अग्रहणादेः अविद्यात्रयस्य उपलब्धेः। अत्र आह एवं तरी ज्ञातु धर्मः अविद्या न करणे चक्षुषि तैमिरिक तैमिरिक तैमिरिकत्वादि दोषोपलब्धेः। यत्तु मन्यसे ज्ञातृधर्मः अविद्या तदेव च अविद्याधर्मवत्वं क्षेत्रज्ञस्य संसारित्वं तत्र यदुक्तम् ईश्वरः एव क्षेत्रज्ञः न संसारी इति एतद् अयुक्तम् इति तत् न यथा करणे चक्षुषि विपरीतग्राहकादिदोषस्य दर्शनात् न विपरीतादिग्रहणं तन्निमित्तं वा तैमीरिकत्वादिदोषः ग्रहीतुं चक्षुषः संस्कारेण तिमिरे अपनीते ग्रहीतुम् अदर्शनात् न ग्रहीतु धर्मः यथा तथा सर्वत्रैव अग्रहण विपरीत संशय प्रत्ययास्तन्निमित्ताः करणस्यैव कस्यचित् भवितुम् अर्हन्ति न ज्ञातुः क्षेत्रज्ञस्य। संवेद्यत्वाच्च तेषां प्रदीपप्रकाशवत् न ज्ञातुधर्मत्वं संवेद्यत्वात् एव। स्वात्मव्यतिरिक्तसंवेद्यत्वं सर्वकरणवियोगे च कैवल्ये सर्ववादिभिः अविद्यादिदोषवत्वानुभ्युपगमात् अविद्यादिदोषवत्वान्नभ्युपगमात्। आत्मनः यदि क्षेत्रज्ञस्य अग्न्युष्णवत् स्वधर्मः ततः न कदाचिदपि तेन वियोगः स्यात्। अविक्रियस्य च व्योमवत् सर्वगतस्य अमूर्तस्य आत्मनः केनचित् संयोगवियोगानुपपत्तेः सिद्धं क्षेत्रज्ञस्य नित्यमेव ईश्वरत्वम् अनादित्वान्निर्गुणत्वात् इत्यादीश्वरवचनाच्च। ननु एवं सति संसारसंसारित्वाभावे शास्त्रानर्थक्यादिदोषः स्यात् इति चेत् न। सर्वैरभ्युपगतत्वात् सर्वैः हि आत्मवादिभिः अभ्युपगतः दोषः न एकेन परिहर्तव्यः भवति। कथम् अभ्युपगतः इति मुक्तात्मनां हि संसारसंसारित्वव्यवहाराभावः सर्वैः एव आत्मवादिभिः इष्यते। न च तेषां शास्त्रानर्थक्यादिदोषप्राप्तिः अभ्युपगता तथा न क्षेत्रज्ञानाम्
ईश्वरैकत्वे सति शास्त्रानर्थक्यं भवतु अविद्याविषये च अर्थवत्वं यथा यथा द्वैतिनां सर्वेषां बन्धावस्थायाम् एव शास्त्राद्यर्थत्वत्वं शास्त्रार्थवत्वं न मुक्तावस्थायाम् एवं ननु आत्मनः बन्धमुक्तावस्थे परमार्थतः एवं वस्तुभूते द्वैतीनां सर्वेषाम् अतः हेयोपादेयतत्साधनसद्भावे शास्त्राद्यर्थवत्वं स्यात् अद्वैतिनां पुनः द्वैतस्य अपरमार्थत्वात् अविद्याकृतत्वात् बन्धावस्थायाश्च आत्मनः अपरमार्थत्वे निर्विषयत्वात् शास्त्राद्यानर्थक्यम् इति चेत् न आत्मनः अवस्थाभेदानुपपत्तेः यदि तावत् आत्मनः बन्धमुक्तावस्थे युगपत् स्यातां क्रमेण वा युगपत् तावत् विरोधात् न संभवतः स्थितिगति इव एकस्मिन् क्रमभावित्वे च निर्निमित्तत्वे अनिर्मोक्षप्रसङ्गः अन्यनिमित्तत्वे च स्वतः अभावात् अपरमार्थत्वप्रसङ्गः तथा च सति अभ्युपगमहानिः किंच बन्धमुक्तावस्थयोः पौर्वापर्यनिरूपणायां बन्धावस्था पूर्वं प्रकल्प्य अनादिमति अन्तवति च तच्च प्रमाणविरुद्धं तथा मोक्षावस्था आदिमति अनन्ता च प्रमाणविरुद्धैव अभ्युपगम्यते न च अवस्थावतः अवस्थान्तरं गच्छतः नित्यत्वम् उपपादयितुं शक्यम् अथ अनित्यत्वदोषपरिहाराय बन्धमुक्तावस्थाभेदः न कल्प्यते अतः द्वैतीनाम् अपि शास्त्रानर्थक्यादिदोषः अपरिहार्य एव इति समानत्वात् न अद्वैतवादिना परिहर्तव्यः दोषः न च शास्त्रानर्थक्यम् यथा प्रसिद्धा विद्वत्पुरुषविषयत्वात् शास्त्रस्य अविदुषां हि हेत्वोः अनात्मनोः आत्मदर्शनं न विदुषां विदुषां हि फलहेतुभ्याम् आत्मनः अन्यत्वदर्शने सति तयोः अहमिति आत्मदर्शनानुपपत्तेः न हि अत्यन्तमूढः उन्मत्तादिरपि जलाग्न्योः छायाप्रकाशयोः वा ऐकात्म्यं पश्यति किमुत विवेकी तस्मात् न विधिप्रतिषेधशास्त्रं तावत् फलहेतुभ्याम् आत्मनः अन्यत्वदर्शिनः भवति न हि देवदत्त त्वम् इदं कुरु इति कस्मिंश्चित् कर्मणि नियुक्ते विष्णुमित्रः अहं नियुक्तः इति तत्रस्थः नियोगं शृण्वन् अपि प्रतिपद्यते वियोगविषयविवेकाग्रहणात् तु उपपद्यते प्रतिपत्तिः तथा हेत्वोः अपि ननु प्राकृतसम्बन्धापेक्षया युक्तैव प्रतिपत्तिः शास्त्रार्थविषया फलहेतुभ्याम्
अन्यात्मविषयदर्शने अपि सति इष्टफलहेतौ प्रवर्तितः अस्मि, अनिष्टफलहेतोश्च निवर्तितः अस्मि इति। यथा पितृपुत्रादीनाम् इतरेतर आत्मानि आत्मान्यत्वदर्शने आत्मा अन्यत्वदर्शने सति अपि अन्योन्य नियोग प्रतिषेधार्थ प्रतिपत्तिः न व्यतिरिक्तात्म दर्श व्यतिरिक्तात्म दर्शन प्रतिपत्तेः प्रागेव फलहेतोः आत्माभिमानस्य सिद्धत्वात् प्रतिपन्न नियोग प्रतिषेधार्थः प्रतिपन्न नियोग प्रतिषेधार्थः हि फलहेतुभ्याम् आत्मनः अन्यत्वं प्रतिपद्यते न पूर्वं। तस्मात् विधि प्रतिषेध शास्त्रम् अविद्वद्विषयम् इति सिद्धम्। ननु स्वर्गकामः यजेत न कलञ्जं भक्षयेत् इत्यादौ आत्मव्यतिरेकदर्शिनाम् अप्रवृत्तौ केवल देहाद्यात्मदृष्टिनां च अतः कर्तुः अभावात् शास्त्रानर्थक्यम् इति चेत् न। यथा प्रसिद्धतः एव प्रवृत्ति उपपत्तेः ईश्वर क्षेत्रज्ञैकत्वदर्शी ब्रह्मवित् तावत् न प्रवर्तते, तथा नैरात्म्यवाद्यपि नास्ति परलोकः इति न प्रवर्तते। यथा प्रसिद्धः तु विधिप्रतिषेधशास्त्रश्रवणान्यथानुपपत्त्या अनुमितित्वात्मास्तित्वः अनुमित आत्मा अस्तित्वः आत्मविशेषानभिज्ञः कर्मफलसञ्जाततृष्णः श्रद्धानतया च प्रवर्तते इति सर्वेषां न प्रत्यक्षम् अतः न शास्त्रानर्थक्यम्। विवेकिनाम् अप्रवृत्तिदर्शनात् तद् अनुगामिनाम् अप्रवृत्तौ शास्त्रानर्थक्यम् इति चेत् न। कस्यचिदेव विवेकोपपत्तेः अनेकेषु प्राणिषु कश्चिदेव विवेकी स्यात् यथा इदानीं। न च विवेकिनम् अनुवर्तन्ते मूढाः रागादिदोषतन्त्रत्वात् प्रवृत्तेः अभिचरणादौ च प्रवृत्तिदर्शनात् स्वाभाव्याच्च प्रवृत्तेः स्वभावस्तु प्रवर्तते इति हि उक्तम्। तस्मात् अविद्यामात्रं संसारः यथा दृष्टविषयः एव न क्षेत्रज्ञस्य केवलस्य अविद्या तत्कार्यं च न च मिथ्याज्ञानं परमार्थवस्तु दूषयितुं समर्थं न हि ऊषरदेशं स्नेहेन पङ्कीकर्तुं शक्नोति मरीचि उदकम् तथा अविद्या क्षेत्रज्ञस्य न किञ्चित् कर्तुं शक्नोति। अतश्चेत् अमुक्तम् क्षेत्रज्ञं चापि मां विद्धि अज्ञानेनावृतं ज्ञानम् इति च। अथ किम् इदं संसारिणाम् इव अहम् एवं मम एव इदम् इति पण्डितानामपि शृणु। इदं तत् पाण्डित्यं यत् क्षेत्रे एव आत्मत्वदर्शनं। यदि पुनः क्षेत्रज्ञम् अविक्रियं पश्येयुः ततः न भोगं कर्म वा आकाङ्क्षेयुः मम स्यात् इति। विक्रिया एव भोगकर्मणि। अथ एवं सति फलार्थित्वात् अविद्वान् प्रवर्तते। विदुषः पुनः अविक्रियात्मत्वदर्शिनः फलार्थित्वाभावात् प्रवृत्त्यनुपपत्तौ
कार्यकरणसङ्घात व्यापारोपरमे निवृत्तिः उपचर्यते। इदं च अन्यत् पाण्डित्यं केषाञ्चित् अस्तु क्षेत्रज्ञः ईश्वरः एव। क्षेत्रं च अन्यत् क्षेत्रज्ञस्य एव विषयः। अहं तु संसारी सुखी दुःखी च संसारोपपरमश्च मम कर्तव्यः क्षेत्रक्षेत्रज्ञविज्ञानेन ध्यानेन च ईश्वरं क्षेत्रज्ञं साक्षात् कृत्वा तत्स्वरूपावस्थान अवस्थानेन इति। यश्च एवं बुध्यते यश्च बोधयति नासौ क्षेत्रज्ञः इति। एवं मन्वानः यः स पण्डितापसदः संसारमोक्षयोः शास्त्रस्य च अर्थवत्त्वं करोमि इति आत्मः स्वयं मूढः अन्यांश्च व्यामोहति शास्त्रार्थ संप्रदायरहितत्वात् श्रुतिहानिम् अश्रुतकल्पनां च कुर्वन् तस्मात् असम्प्रदायवित् सर्वशास्त्रविद् अपि मूर्खवत् एव उपेक्षणीयः। यत्तु उक्तम् ईश्वरस्य क्षेत्रज्ञैकत्वे संसारित्वं प्राप्नोति क्षेत्रज्ञानां च ईश्वरैकत्वे संसारिणः अभावात् संसाराभावप्रसङ्गः इति। एतौ दोषौ प्रयुक्तौ विद्याविद्ययोः वैलक्षण्याभ्युपगमात् इति। कथम् अविद्यापरिकल्पितदोषेण तद्विषयं वस्तु पारमार्थिकं न दुष्यति इति। तथा च दृष्टान्तः दर्शितः मरिच्यम्भसा ऊषरदेशः न पङ्कीक्रियते इति। संसारिणः अभावात् संसाराभावप्रसङ्गदोषः अपि संसारसंसारिणोः अविद्याकल्पितत्वोपपत्त्या प्रयुक्तः। ननु अविद्यावत्त्वम् एव क्षेत्रज्ञस्य संसारित्वदोषः। तत्कृतं च सुखित्वदुःखित्वादि प्रत्यक्षम् उपलभ्यते इति चेत् न। ज्ञेयस्य क्षेत्रधर्मत्वात् ज्ञातुः क्षेत्रज्ञस्य तत्कृतदोषानुपपत्तेः यावत् किञ्चित् क्षेत्रज्ञस्य दोषजातम् अविद्यमानम् आसञ्जयसि तस्य ज्ञेयत्वोपपत्तेः क्षेत्रधर्मत्वम् एव न क्षेत्रज्ञधर्मत्वम्। न च तेन क्षेत्रज्ञः दुष्यति ज्ञेयेन ज्ञातुः संसर्गानुपपत्तेः। यदि हि संसर्गः स्यात् ज्ञेयत्वम् एव न उपपद्येत। यदि आत्मनः धर्मः अविद्यावत्त्वं दुःखित्वादि च कथं भोः प्रत्यक्षम् उपलभ्यते कथं वा क्षेत्रज्ञधर्मः। ज्ञेयं च सर्वं क्षेत्रं ज्ञाता एव क्षेत्रज्ञः इति अवधारिते। अविद्यादुःखित्वादेः क्षेत्रज्ञविशेषणत्वं क्षेत्रज्ञधर्मत्वं तस्य च प्रत्यक्षोपलभ्यत्वम् इति। विरुद्धम् उच्यते अविद्यामात्रावष्टम्भात् केवलम्। अत्र आह सा अविद्या कस्य इति यस्य दृश्यते तस्य एव। कस्य दृश्यते इति अत्र उच्यते अविद्या कस्य दृश्यते इति प्रश्नः निरर्थकः। कथं दृश्यते चेत् अविद्या तद्वत् तद्वन्तम् अपि पश्यसि न च तद्वदिति तद्वदिति तद्वति
तद्वती उपलभ्यमाने सा कस्य इति प्रश्नः युक्तः। न हि गोमती उपलभ्यमाने गावः कस्य इति प्रश्नः अर्थवान् भवति। ननु विषमः दृष्टान्तः गवां तद्वतश्च प्रत्यक्षत्वात् तत्सम्बन्धः अपि प्रत्यक्षः इति प्रश्नः निरर्थकः। न तथा अविद्या तद्वांश्च प्रत्यक्षौ, यतः प्रश्नः निरर्थकः स्यात्। अप्रत्यक्षेण अविद्यावता अविद्यासम्बन्धे ज्ञाते किं तव स्यात्? अविद्यायाः अनर्थहेतुत्वात् परिहर्तव्या स्यात्। यस्य अविद्या सः तां परिहरिष्यति। ननु मम एव अविद्या, जानासि तर्हि अविद्यां तद्वन्तं च आत्मानं। जानामि न तु प्रत्यक्षेण अनुमानेन चेत् जानासि कथं सम्बन्धग्रहणं। न हि तव ज्ञातुः ज्ञेयभूतया अविद्यया तत्काले सम्बन्धः ग्रहीतुं शक्यते। अविद्यायाः विषयत्वेन एव ज्ञातुः उपयुक्तत्वात्, न च ज्ञातुः अविद्यायाः च सम्बन्धस्य यः ग्रहीता। ज्ञानं च अन्यत् तद्विषयं सम्भवति अनवस्थाप्राप्तेः। यदि ज्ञात्रापि ज्ञेयसम्बन्धः ज्ञायते, अन्यः ज्ञाता कल्प्यः स्यात्, तस्यापि अन्यः इति अनवस्था अपरिहार्या। यदि पुनः अविद्या ज्ञेया, अन्यद्वा ज्ञेयम् एव, तथा ज्ञातापि ज्ञाता एव न ज्ञेयं भवति। यदा च एवम् अविद्या दुःखित्वाद्यैः न ज्ञातुः क्षेत्रज्ञस्य किञ्चित् दुष्यति। ननु अयमेव दोषः यत् दोषवत् क्षेत्रविज्ञातृत्वं न विज्ञानस्वरूपस्यैव अविक्रियस्य विज्ञातृत्वोपचारात्। यथा उष्णतामात्रेण अग्नेः तृप्तिक्रियोपचारः। तद्वत् यथा अत्र भगवता क्रियाकारकफलात्मत्वा भावः आत्मनि स्वतः एव दर्शितः, अविद्याध्यारोपितः एव क्रियाकारकादिः आत्मनि उपचर्यते, तथा तत्र तत्र य एवं वेत्ति हन्तारं प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः नादत्ते कस्यचित् पापम् इत्यादि प्रकरणेषु दर्शितः। तथैव च व्याख्यातम् अस्माभिः उत्तरेषु च प्रकरणेषु दर्शयिष्यामः। हन्त तर्हि आत्मनि क्रियाकारकफलात्मतायाः स्वतः अभावे अविद्यया च अध्यारोपितत्वे कर्माणि अविद्वत् कर्तव्यानि एव न विदुषाम् इति प्राप्तम्। सत्यम् एवं प्राप्तम्। एतदेव च न हि देहभृता शक्यम् इत्यत्र दर्शयिष्यामः। सर्वशास्त्रार्थोपसंहारप्रकरणे च समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा इत्यत्र विशेषतः दर्शयिष्यामः। अलम् इह बहुप्रपञ्चनेन इति उपसंह्रियते। इदं शरीरम् इत्यादि श्लोकोपदिष्टस्य क्षेत्राध्यायार्थस्य संग्रहश्लोकः अयम् उपन्यस्यते। तत्क्षेत्रं यच्च इत्यादि व्याचिख्यासितस्य हि अर्थस्य संग्रहोपन्यासः न्याय्यः इति।
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः